इन्द्रांशुरूपवत्सरद्युतिः अमृतांशोद्भवो भानो शशविद्युः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकृत्पात्र कामप्रद प्रभुः युगादिकृत्यगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्येष्टा शिखण्डिपुरुषोऽसः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणदो वासवानुजः अपाहितविज्ञानः प्रबन्धप्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्वानो वायुदेवो पुरन्दरः अनुकूलशतावत्ता पद्मे पद्मविवेक्षणः पद्मनाभो रविन्द्राक्ष पद्मगर्भशरीरपुत्रो महाजीवपुत्रो रुद्रात्मा महाश्लोकरुडध्वजः अतुलाक्षरभो भीमः समयज्ञो हरिहरिः सर्वलक्षणलक्षणः विक्षरो मार्गो हेतो दामोदरसः मणियरो महाभागो वेगवानः उद्भवो देव श्रीगर्भ परमेश्वरः करणमुद्रः विगर्ता गणोभुवः व्यवसायो व्यवसानः संस्थानस्थानोद्भवः तरति कर्मस्तश्च दुष्टपुष्टस्वेक्षणः रामो विरामो यजो मायो नयो नयनः वीरशक्तिमानः श्रेष्ठो धर्मो विष्णुः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणपुरुषः हिरण्यगर्भः हिरण्यो व्याप्तो भारतप्रतोषः उद्भवजनशतावरणो विश्रामो विश्वकर्मः विश्वानस्तानो प्रधानो अर्थविलग्नो महापुरुषो महाभोगो महामहतनः अनिर्विघ्नः सविशो भूधर्मयो महामनः नक्षत्रे वेदिकक्षते शतांशाः समीरणः येनेजो मणिदत्ता विदुसंरक्षकगतिः सर्वदर्शी विमुक्तात्मा सर्वयोग्यानुत्तमः सुगतः सुमुखः सूक्ष्मः सुकोशः सुगतस्तु मनोहरो वीरमाभूतिधारणः स्थापनोत्सवशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्स्येकर्मगमोदनित्यक्षरः धर्मगोधर्मकृद्धर्मे सतसक्षरमक्षरम् अधिनाथः सहस्राक्षुतकालक्षणः ब्रह्मश्रीनि संसस्तः सिंहो बुद्धमहेश्वरः आदिदेवो महादेवो देवेशो देवपुत्रो उत्तरोगो अनेकोक्तः ज्ञानगम्यकारणः शरीरभूतभूतोक्तः अभिनिरोधकनः सोमो सोमः विनयो सत्यसन्धो दाशारः सात्वतां जीवो विनयः विक्रमः अम्बो निरन्तात्मा महोदयजीवनसः आर्यमहाश्रीसाभाव्यो दिनाविक्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्माधिकृतः महर्षिकविलाचार्य पुरन्यो वेदिनीपतिः त्रिपदाक्षरदाप्तक्षो महाशृङ्गापुराणो महावराहो गोविन्दः कनकाङ्कने तुल्यो कबीरो गहनो कुब्जशेखरराधरः वेदास्वाङ्गो जगन्नाथसङ्कर्षणोऽष्टः वरणो वारणो पुष्टाक्षराक्षो महामनः भगवान् भगवान् आदित्यो विराजस्य दिव्यविष्णुसर्वविद्यासो व्यासकलयोनिजः सन्न्यासकृत्यमध्यान्तो निष्ठाशान्तिरायणं शुभाङ्गशान्तिदर्शश्च कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः मणिवर्गे निवृत्तात्मा संक्षेप्राक्षे मधुसुखः श्रीवत्सवक्षा श्रीवासा श्रीपतिः श्रीमताम्बरः श्रीधर श्रीनिवासा श्रीनिधिः श्रीविभावनः श्रीधर श्रीधर श्रेय श्रीमान् लोकत्रयश्रेयः सप्तशतनशतानन्दो नन्दी ज्योतिगणेश्वरः विजयात्मा विधेयात्मा सख्येन्द्रियः उदयेन सर्वदाशो रनीशास्त्रस्थिरः भूषयो भूषणो भूतिर्विश्वकाशो प्रकाशनः
प्रतिरथप्रद्युम्नो मितविक्रमः कालनेमि निहाशूरे शौरिशूरगणेश्वरः त्रिलोकात्मा त्रिलोकेश केशवाकेशवा हरिः कामदेव कामपाल कामी कान्तकृतागमः अनिर्देशो विष्णु निर्योधनो धनञ्जयः ब्रह्मण्यो ब्रह्मरुद्रह्म ब्रह्म ब्रह्मविवर्तनः ब्रह्मविद्ब्रह्मणो ब्रह्मे ब्रह्मज्ञो ब्रह्मणप्रियः महाक्रमो महाकर्मा महातेज महारः महाक्रतुर्महायज्ञो महायज्ञो महाकविः सत्य सर्ववेदोदारणप्रियः पूर्णा पूरयिता पुण्य पुण्यकीर्तिनामया मनोजलस्य सकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुदसुनामिः सद्गति सद्गति सत्ता सद्बुद्धि सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासः सुयामनः भूतावासो वासुदेव सर्वासुदेव नरः दर्पः दर्पदो दुर्गो दुर्धरो पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिशताननः लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनागदे वीरः विषमशून्यो गृहाशीलचलश्चलः अमाणिमाणदो मान्यो लोकस्वामी विलोकदृत् सुमेधा वेददो धन्य सत्यवेदाधराधरः तेजो वृषो विद्यः सर्वशस्त्रविनिपतः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदागदः चतुर्मूर्ते चतुर्बाहो चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतं सुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः आर्को वाचशृङ्गी जयन्त सर्वविद्यये सुवर्णबिन्दुरक्षोभ्य सर्वभागेश्वरेश्वरः महाव्रतो महाकर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निरः अमृताशो सदोतुकः सुलभ सुहृद सिद्ध शत्रुजिषुरः ज्ञानो दोदुम्बरो शस्त्र चारुराद्रनिशुगनः सहस्राक्षी सप्तजिह्वा सप्तैजा सप्तवाहनः अमूर्तिरणो चित्तो भयनाशनः अनुर्बृहत्स्थूलो गुणबुद्धिर्गुणो महान् अद्भुतस्वाद्भुतस्वास्य प्राग्वंशो वंशवर्धनः भारतोत्कलतो योगी योगी सत्यधर्मपरायणः अभिप्राय प्रिय प्रिय रविर्विलोचन सूर्य सविता रविलोचनः अनन्तो युक्तभुक्ता सुखदो नैकदोग्रजः अनिर्विण्णः सहमति लोकाधिष्ठानमस्तः सनातनः स्वस्तिदा स्वस्तिदु स्वस्ति स्वस्तिदु स्वस्ति दक्षिणः आरुद्र कुण्डली चक्री विक्रमोचितशासनः शब्दादिका शब्दसः सिंचितः अक्रूरपेशलो दक्षो दक्षिणाक्षिमिनापरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तरणमधुसरिव्याप्योन्योतसंगमनः वीरारक्षणो सन्तो जीवनपर्यवसुतः अनन्तरूपो अनन्तश्रीनिकमन्युर्वयापः चतुरश्चोदवीरात्मा विदिशो व्याधिशोदिशः अनादिर्भूतो लक्ष्मी सुखेरो रुचिराङ्गः जननो जन्मजन्मपराक्रमः आधारणे प्रमाणं प्राणविलया प्राणभृत्प्राणजीवनः तत्त्वं तत्त्ववेदात्मानजन्मकृतिरागः रूपवासः यज्ञो यज्ञमले यज्ञाङ्गो यज्ञवाहनः यज्ञकृतज्ञकृतज्ञी यज्ञकृतज्ञसारणः यज्ञान्तर्यज्ञानमयेव च आत्मयोनिः स्वयं जातो वैगानसामगायनः
దేవకీనందన శాపనాశన శంకరుందకి రథాంగపాణి రక్షోభ్య సర్వప్రహరణాయుధ శంఖపుందందకి చక్రీ శాంతగజాగజ రథాంగపాణి రక్షోభ్య సర్వప్రహరణాయుధ శంఖీ చక్రీ జనందకి శ్రీమన్నారాయణ విష్ణు వాసుదేవో శ్రీమన్నారాయణ విష్ణు వాసుదేవో మన ఛానల్ని చూస్తున్న ప్రతి ఒక్కరూ సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ చేయడం మర్చిపోకండి.